श्रीगणेशाय नमः। श्रीसाम्बुसदाशिवाय नमः। अथ संक्षिप्तरुद्राभिषेकपाठः। ॐ गणनाथ सरस्वती रविशुक्रबृहस्पतीन् पञ्चेतान् सस्मरे नित्यं वेदवाणीं प्रवर्तयेत्। ॐ श्री वेदपुरुषाय नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहम जानि गर्भधमा त्वं जासि गर्भधम् गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहत्युष्णिहाककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचिभिः संयन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारेखयः सप्तदेव्याः पूर्वे खां पन्था मनोदिश्य धीरा अन्वालेभिरे रथ्यो न रश्मिन्न जज्जाग्रतो दूरमुदैति दैवन् तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिकान् ज्योतिरे कन्तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे खुद्धीराः यदपूर्वं चक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत्परिग्रहीतममृतेन सर्वं जेन यज्ञस्तायते सप्तहोतात्तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजो गुंखि यस्मिन् प्रतिष्ठिता रथनाभाविपाराः यस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वा निवजन्मनुख्यान्नेनीयते भेषुभ्रेवार्जिन इव हृत्प्रतिष्ठन् जदजिरन् जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्य सानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्यायाश्च पुरुषः पादोष्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुषः पादोष्येहा भवत् पुनः ततो बिख्वं व्यक्रा मत्सासना नसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूतः संभृतं प्रखदाज्यम् पशुस्ताश्चक्रे वायव्यान्नारण्याग्राम्याश्च जे तस्माद्यज्ञात् सर्वहूतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दस्वा अजायन्त जे केचो भयादतः गावो जग्गिरे तस्मात् जाता अजावयः
तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋखजश्च ये यत्पुरुखं व्यदधुः कतिधाप्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्याङ्गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिष्णोर्द्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुखेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म इद्मः शरद्धविः सप्तास्यासं परिधयस्त्रिः सप्तसमिधः कृताः देवाज्यदज्ञन्तन्वानान् अबध्नन् पुरुखं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमा न्यासन् ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यन्नाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा बीजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा यो देवेभ्य आतपतिज्यो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण हरिः ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयं तन्त्वा नु देवा मदन्तु ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृत्यन्मर्त्यं च हिरण्येन सविता रथेनाद्देवो जातिभुवनानि पश्यन् ॐ भू ॐ भुवः ॐ स्वः हरिः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्सस्तवे शिवाङ्गिरित्रताङ्कुरुमाहि गुंसीः पुरुखं जगत शिवेन वचसा त्वागिरिसाच्छाबदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्य वोच्यदधिवक्ता प्रथमो देव्योऽभिखक अहिश्च सर्वाञ्जम्भयश्च सर्वाश्च जातु धान्योद्धराचिः पराशुभ
असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखागुंहेड ईमहे अशौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्जाम् जाश्च ते हस्त इखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेत्रिमि दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुत्व विश्वतः अथौज इखुदिस्तवारे अस्मन्निधेहितम् अवतत्यधनुष्टगुं सहस्राक्षसते क्षुधे निशीर्य शल्यानां मुखा शिवो नः शुमना भव नमस्त आयुधाया नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्ष्यन्तमुतमान उक्षितं मानो बधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मान आयुखिमानो गोकुमानो अश्वेखुरीरिखः मानो वीरान्युद्रभामिनो वधीर्हविक्मन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्र आभुवदूति सदा वृधः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानाम गुंहिष्टो मत्सदन्धसः दृढाच्चिदारुजे वसु अभिखुणः सखीनां मविता चरित्रिणां सतं भवाश्युतिभिः कया त्वन्न ऊत्याभिप्रबन्धशे बृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः पर्जन्यो अभिवरेखतु आहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रा वरुणारातहव्या सन्न इन्द्रा पूखणा वाजसातौ शमिन्द्रा सोमा सुविताय संयोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संयोरविस्रवन्तु नः ह्योना पृथिविनो भवान्क्षरान्निवेशनि यच्छानः सर्म सप्रथाः
आपो हिष्टामयो भुवस्तान ऊर्जे दधातनः महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य छयाय जिन्वथ आपो जनजथाच्चनः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृतेद्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्ष्यन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्ष्ये मित्रस्य चक्षुषा समीक्ष्यामहे धृतेद्रिगुंहमा ज्योक्ते सन्दृशिजीव्या संयोक्ते सन्दृशिजीव्यासम् नमस्ते हरसे शोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः सुमित्रियान् आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टि अञ्च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात्त हरिः ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओषधीकुपयो दिव्यन्तरिक्षे पयोद्धाः पयस्वतीः प्रदिशः सन्तु मह्यम् ॐ विष्णोरराटमसि विष्णोः स्नप्थेस्तो विष्णोः शूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ॐ शिवो नाम शिश्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्त्ययाम्या युखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितर्दुरितानि पराशुभ जद्भद्रन्तन्न आशुव ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि
ॐ सर्वेखां वा एकवेदानां गुङ्रसो यस्साम सर्वेखां ये वैनमेतद्वेदाना गुङ्रसेनाभिषिञ्चति हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहम जानि गर्भधमा त्वम जासि गर्भधम् गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचीभिः संयन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारेखयः सप्तदेव्याः पूर्वे खां पन्था मनोदिश्य धीरा अन्वालेभिरे रथ्यो न रश्मिन्न जज्जाग्रतो दूरमुदैति दैवन् तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिकां ज्योतिरे कन्तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपसो मनीक्षिणो यज्ञे कृण्वन्ति विदथे खुद्धीराः यदपूर्वं चक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत्परिग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोतात्तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजो गुंखि यस्मिन् प्रतिष्ठिता रथनाभाविपाराः यस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वान्निव जन्मनुख्यान्नेनीयते भेषुभ्रेवार्जिन इव प्रतिष्ठन् जदजिरन् जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशेरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्य सानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्यायाश्च पुरुषः पादोष्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुषः पादोष्येहा भवत् पुनः ततो भिक्वं व्यक्रा मत्सासनान्नसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यर्चत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वभूतः सम्भृतं प्रखदाज्यम् पशुस्ताश्चक्रे वायव्यान्नारण्याग्राम्याश्च जे तस्माद्यज्ञात् सर्वभूतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दस्वा अजायन्त जे केचो भयादतः गावो ह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋखजश्च जे यत्पुरुषं व्यदधुः कतिधाप्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते
ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य यद्वैश्यः पदव्याङ्गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिष्णोर्द्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात्तथा लोकान् अकल्पयन् यत्पुरुखेण हविखा देवा जज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जदज्ञन्तन्वानान् अबध्नन् पुरुखं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमा न्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यन्नाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा बीजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा यो देवेभ्य आतपतिज्यो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन् जस्त्वेवं ब्राह्मणो विद्यातस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण हरि ओम मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयं तन्त्वा नु देवा मदन्तु ओम आकृष्णेन रजसा वर्तमानो निवेशयन्नमृत्यन्मर्त्यं च हिरण्येन सविता रथेनाद्देवो जाति भुवनानि पश्यन् ओम भू ओम भुवः ओम स्वः हरि ओम नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्सस्तवे शिवाङ्गिरित्रताङ्कुरुमा हि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्छाबदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्यवोच्चदधिवक्ता प्रथमो देव्यो भिखक अहिश्च सर्वाञ्जम्भयश्च सर्वाश्च जातु धान्योद्धराचिः पराशुभ असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखा गुंहेड ईमहे अशौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः
नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्जाम् जाश्च ते हस्त इखवः पराता भगवो वप विजन्धनुः कपर्दिनो विसल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेत्रिमि दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तो विश्वतः अथौज इखुदिस्तवारे अस्मन्निधेहि तम् अवतत्य धनुष्टगुं सहस्राक्षसते क्षुधे निसीर्य शल्यानां मुखा शिवो नः शुमना भव नमस्त आयुधाय नात्तताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्ष्यन्तमुतमान उक्षितं मानो बधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररीरिखः मानस्तोकेतनये मान आयुखिमानो गोकुमानो अश्वेखुरीरिखः मानो वीरान्युद्रभामिनो वधीर्ह विक्मन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्र आभुवदूति सदा वृधः सखा कया सचिष्टयावृता कस्त्वा सत्यो मदानामगुंहिष्टो मत्सदन्धसः दृढाच्चिदारुजे वसु अभीखुणः सखीनां मविता चरित्रिणां सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रबन्धशे बृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः पर्जन्यो अभिवरेखतु आहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रा वरुणारातहव्या सन्न इन्द्रा पूखणा वाजसातौ शमिन्द्रा सोमा सुविताय संयोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संयोरविस्रवन्तु नः ह्योना पृथिविनो भवान्क्षरान्निवेशनि यच्छानः सर्म सप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातनः महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य छयाय जिन्वथ आपो जनजथाच्चनः
द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृतेद्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्ष्यन्तां मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्ष्ये मित्रस्य चक्षुषा समीक्ष्यामहे धृतेद्रिगुंहमा ज्योक्ते सन्दृशिजीव्या संयोक्ते सन्दृशिजीव्यासम् नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः सुमित्रियान् आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जो अस्मान् द्वेष्टियं च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात्त हरिः ओम स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओषधीकुपयो दिव्यन्तरिक्षे पयोद्धाः पयस्वतीः प्रदिशः सन्तु मह्यम् ॐ विष्णोरराटमसि विष्णोः स्नप्थेस्तो विष्णोः शूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ॐ शिवो नामाश्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्त्ययाम्या युखेनाद्याय प्रजननाय स्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितर्दुरितानि पराशुभ जद्भद्रन्तन्न आशुभ ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वेखां वा एकवेदानां गुंरसो यस्साम सर्वेखां मे वैनमेतद्वेदाना गुंरसेनाभिखिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वा अरिष्टसुशान्तिर्भवतु हर हर महादेव
यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। अनेन कृतेन श्री रुद्रीपाठसहित रुद्राभिषेककर्मणा श्री भवानी शंकर महारुद्रः प्रीयतां न मम। ओम श्री सांब सदा शिवार्पणमस्तु। हर हर महादेव, हर हर महादेव, हर हर महादेव। ओम